అందరికీ నమస్కారం. నా పేరు శ్రీహర్ష. నేను 9వ తరగతి చదువుతున్నాను. ద్వాదశోऽధ్యాయः భక్తి యోగः. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తా స్వాం పర్యుపాసతే ते चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. श्रीभगवानुवाच मय्यावेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः. ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्निवयेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतविषयकाः. क्लेशोऽधिगतमस्तेषाम् अव्यक्ता सत्त्वचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते. ये तु सर्वाणि कर्माणि मया सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्ते उपासते तेषामहं समुद्दग्धा मृत्युसंसारसागरात् भवामि नलितात् पाठा मय्यावेशितचेतसा. मय्येव मन आदस्व मय बुद्धिं निवेशय निवसिष्यसि वय्येव अधः ऊर्ध्वं न संशयः. अधचित्तं समाधातुं न शक्नोषि वै स्थिरम् अभ्यासयोगेन ततो मामिध्यात्तुं धनञ्जय. अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. अदेतव्यप्रशक्तोऽसि कर्तुं मद्योगमश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान्. श्रेयो हि ज्ञानाभ्यासात् ध्यानात् ज्ञानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्. ಧನ್ಯವಾದ.